इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना निर्यातम् उद्दिश्य रसायनमुक्तं प्राकृतिककृषेः आह्वानं कृतम्। इण्डिगो इत्यनेन अस्य मासस्य 31 दिनाङ्कपर्यन्तं पश्चिमेशियादेशात् इस्तान्बुल् देशाच्च यात्रार्थं निःशुल्कं निरस्तीकरणं विस्तारितम्। उत्तराखण्डस्य चारधामयात्रायाः कृते अद्य ऑनलाइन पञ्जीकरणं समारब्धम्। अपि च ऑल इंग्लैंड ओपन बैडमिण्टन् चैम्पियनशिप क्रीडायां लक्ष्यसेनः अद्य रात्रौ अन्तिमाष्टस्पर्धायां चीनदेशस्य ली शीफेंग इत्यमुं सम्मुखीकरिष्यति। अथ वार्ताः विस्तरेण। कृषिः भारतीय अर्थव्यवस्थायाः मेरुदण्डः, दीर्घकालीन विकासयात्रायाः महत्वपूर्णः स्तम्भः च अस्तीति प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तम्। कृषिः तथा ग्रामीणपरिवर्तनम् इत्यस्मिन् विषये आयव्ययक वेबिनार इत्यस्य अनन्तरम् आयोजितां वेबिनार चर्चाम् आभासीयमाध्यमेन सम्बोधयन् श्रीमोदी अवदत् यत् कृषिक्षेत्रं सुदृढीकरणाय सर्वकारेण नियमितरूपेण अनेकानि उपायानि कृतानि सन्ति। सः अवदत् यत् अस्मिन् वर्षे केन्द्रीय आयव्ययके कृषिक्षेत्रं ग्रामीणपरिवर्तनं च शक्तिं प्रदत्तास्ति। श्रीमोदी अवदत् यत् भारते सम्प्रति अन्नधान्यानां, द्विदलानां, तैलबीजानां च उत्कृष्टोत्पादनं भवति। आज दालों से लेकर तिलहन तक देश रिकॉर्ड उत्पादन कर रहा है, लेकिन अब जब 21वीं सदी का दूसरा क्वार्टर शुरू हो चुका है, तब कृषि क्षेत्र को नई ऊर्जा से भरना भी उतना ही आवश्यक है। इस साल के बजट में इस दिशा में नए प्रयास हुए हैं। इस वेबिनार में आप सभी के बीच हुई चर्चा बजट प्रावधानों को जल्द से जल्द जमीन पर उतारने में मदद करेंगे। प्रधानमन्त्री श्रीमोदी निर्यातस्य विषये विशिष्टावधानेन सह रसायनमुक्तिकृषिं, प्राकृतिककृषिं च सुदृढीकर्तुम् आग्रहम् अकरोत्। सः अवदत् यत् केन्द्रीय आयव्ययके 26,200 27,200 मध्ये उच्चमूल्ययुत कृषि उत्पादानां विषये अपि विशिष्टावधानं प्रदत्तमस्ति। श्रीमोदीवर्यः अवदत् यत् प्रायः 10 कोटिः कृषकाः प्रधानमन्त्री किसान सम्मान निधि योजनायाः अन्तर्गतं 4 लक्षकोटिरूप्यकाधिकानि धनानि प्राप्तवन्तः। श्रीमोदी अवदत् यत् सर्वकारेण प्रायः 9 कोटि कृषकाणां परिचयपत्राणां डिजिटलीकरणं कृतम्। प्रधानमन्त्रिणा उक्तं यत् सर्वकारः कृषिकार्ये प्रौद्योगिकीति आनेतुं प्रबलं महत्त्वं प्रददाति। श्रीमोदी ख्यापितवान् यत् सर्वकारेण 3 कोटि लखपति दीदी इति निर्माणस्य लक्ष्यं सफलतया प्राप्तमस्ति। तथा च देशे 29,200 इतोपि 3 कोटि लखपति दीदी योजयितुं लक्ष्यं निर्धारितमस्तीति। लखपति दीदी अभियान की सफलता की भी हमें नई ऊंचाई देनी है। अभी तक गांव की 3 करोड़ महिलाओं को लखपति दीदी बनाने में हम सफल हो चुके हैं। अब 2029 तक 3 करोड़ में और 3 करोड़ जोड़ना है। ये लक्ष्य और तेजी से कैसे प्राप्त किया जाए, इसे लेकर भी आपके सुझाव महत्वपूर्ण होंगे। सत्रेषु पशुपालन मूल्य श्रृंखलायां निजी क्षेत्रस्य निवेशः, उद्यमशीलता च, जलाशयानाम् एकीकृत विकासः, मत्स्यपालनाय अमृत सरोवर इत्यादीनां विषयेषु ध्यानं प्रदीयते। तथैव स्वसहायता उद्यमानां माध्यमेन ग्रामीण महिला उद्यमिनः निर्मितानाम् उत्पादानाम् आपणप्रवेशं वर्धयितुम् अपि चर्चा भविष्यति। पश्चिमेशियायां प्रवर्तमानस्थित्याम् इण्डिगो विमानसंस्थया निरस्तीकरणानां कृते निःशुल्कमुक्तेः घोषणा कृतास्ति।
एकस्मिन् वक्तव्ये इण्डिगो इत्यनेन उक्तं यत् पश्चिमेशिया देशैः इस्तान्बुल् देशाच्च यात्रार्थम् अस्य मासस्य 31 दिनाङ्कपर्यन्तं निरस्तीकरणानां विषये पूर्णमुक्तेः निर्णयः कृतः अस्ति इति। विमानसंस्थया यात्रिभिः सूचितं यत् यदि ते यात्रां कर्तुमिच्छन्ति तर्हि विमानस्य स्थितिम् अवश्यमेव पश्यन्तु इति। अधिकस्पष्टीकरणार्थं यात्रिणः ग्राहकसम्पर्ककेन्द्रे सम्पर्कं कर्तुं शक्नुवन्ति इति इण्डिगो इत्यनेन उक्तम्। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रीय गृहमन्त्री अमित शाहः अद्य अवदत् यत् केन्द्रीय औद्योगिक सुरक्षाबलेन CISF इत्यनेन विना भारतस्य औद्योगिक विकासः असम्भवः एव अस्ति। कटकनगरस्य मुडुलीनगरे CISF इत्यस्य 57तमस्थापनादिवसोत्सवम् अभिसम्बोधयन् श्री शाहः अवदत् यत् देशस्य प्रमुखेषु औद्योगिकसंस्थानेषु सुरक्षां सुनिश्चेतुं बलस्य महत्वपूर्णा भूमिका अस्ति। सः अवदत् यत् महत्वपूर्णसमुद्रीयसौकर्येषु सुरक्षाम् अधिकं सुदृढं कर्तुं शीघ्रमेव पत्तनसुरक्षां CISF संस्थायै समर्पयिष्यते। माओवादिनः विरुद्धस्य युद्धस्य उल्लेखं कुर्वन् गृहमन्त्रिणा अस्य मार्चमासस्यान्तं यावत् भारतं नक्सलमुक्तं भविष्यतीति आत्मविश्वासोऽपि प्रकटितवान्। नरेंद्र मोदी सरकार का एक संकल्प कि 31/3/2026 हम इस देश को नक्सलवाद से मुक्त, और उसमें भी CISF का बहुत बड़ा योगदान है। ओडिशा हो, छत्तीसगढ़ हो या तेलंगाना हो, सभी जगह पे CISF ने नक्सल अभियान के उन्मूलन में एक प्रकार से अपनी भूमिका निभाई है। रक्षामन्त्री राजनाथ सिंहः अद्य अवदत् यत् वर्तमानस्य अनिश्चिततायाः युगे प्रासङ्गिकतायाः सज्जतायाः च एकमात्रमार्गः आत्मनिर्भरता एव अस्ति इति। पश्चिमवङ्गप्रदेशस्य कोलकातानगरे सागरसङ्कल्पः रिक्लैमिंग इंडियाज़ मैरिटाइम ग्लोरी इति रक्षासमुद्रीयसंवादस्य उद्घाटनानन्तरं श्रीसिंहः एतत् उक्तवान्। सः अधोरेखितवान् यत् वर्तमानवैश्विकपरिस्थित्यापूर्तिशृङ्खलायाः साक्षात्कारः, नूतनानां समीकरणानां निर्माणं, समुद्रीयक्रियाकलापानां निरन्तरं वृद्धिः च अभवदिति। मन्त्री प्रत्येकस्मिन् क्षेत्रे स्वावलम्बनस्य सर्वकारस्य सङ्कल्पं पुनः दृढीकृतवान्। मैरीटाइम डोमेन में गतिविधियां लगातार तेजी से बढ़ रही हैं। पहले समुद्र को केवल ट्रेड का माध्यम माना जाता था, लेकिन आज हम स्पष्ट रूप से देख रहे हैं कि समुद्र स्ट्रेटेजिक डोमिनेंस का भी केंद्र बनता जा रहा है। दुनिया बदल रही है और पुराने नोशंस टूट रहे हैं, और यह बात हम पिछले कई वर्षों से लगातार देख रहे हैं। प्रवर्तन निदेशालयेन उद्योगपतिना अनिल अम्बानी इत्यनेन रिलायंस पावर इत्यनेन च सम्बद्धेषु समवायेषु अन्वेषणं समारब्धम्। ईडी इत्यस्य सूत्रानुसारम् अद्य प्रातः काले अन्वेषणं समारब्धम्। सम्प्रति मुम्बई हैदराबाद नगरयोः 10-12 स्थानेषु अन्वेषणं प्रचलति। प्रायः 15 ईडी दलानि अन्वेषणकार्याणि निर्वहन्ति। उत्तराखण्डस्य विश्वप्रसिद्धायाः चारधामयात्रायाः कृते अद्य अन्तर्जालीयपञ्जीकरणं समारब्धम्। भक्ताः पर्यटनविभागस्य आधिकारिकं जालपुटके registration&touristcare.uk.gov.in तथा मोबाइल ऐप टूरिस्ट केयर उत्तराखण्ड इत्यनेन पञ्जीकरणं कर्तुं शक्नुवन्ति। पर्यटन सचिवः धीरज गर्ब्यालः अवदत् यत् अस्मिन् वर्षे अप्रैल मासस्य 29 दिनाङ्के चारधाम यात्रा आरभ्यते। ऑल इंग्लैंड ओपन बैडमिंटन चैंपियनशिप क्रीडायां लक्ष्यसेनः अद्य रात्रौ अन्तिमाष्टस्पर्धायां चीनदेशस्य ली शी फेंग इत्यनेन सह क्रीडिष्यति इति वार्ताः।